शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकम् दैवतम् लोके किं वाप्येकम् परायणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यम् च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिगो भवेत्। ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरच्चेन्नरः सदा। परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजम् शक्तिर्देवकी नन्दनः त्रिसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूपदैत्यान्तम् नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् देवकी नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयादरिनलिन गदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे
कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्व दैत्यैः चित्रम् रम्यते तम् त्रिभुवन वपुषम् विष्णुमीशम् नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम्। मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुम् वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम्। छायायाम् पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये। विश्वम् विष्णुर्वषत्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणद प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमे आत्मा महादृधृत् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः
हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः शुक्लाम्बरधरम् ब्राह्मणशशिवर्णम् च न्यायो नेता समीरणवदनम् ध्यायेत् सर्वविश्वोपशान्तसहस्राक्षस्य व्यासम् वसिष्ठनप्तारम् शावत्तरोत्तमकल्मषम् संवृतः पराशरात्मजम् वन्दे शततापम् तपोनिधिमिललिलोधरयासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः नारायणाय शुद्धाय हेयाय परमात्मने विशिष्टस्य सदैकरूपरूपाय विष्णवे सर्वसङ्कल्पसिद्धिदस्य सारणमात्रेण शर्मसंसारबन्धनवृषोदरः नमस्तस्मै विष्णवे प्रभविष्णवे सागरः ॐ नमो भूयोर्वेद्रभविष्णवे महेन्द्रो वसुदेवैशम्पायनैकरूपश्वाधर्माणशेषेण पावनानि च सर्वशः प्रकाशान्तनवः पुनरेवाभ्यभाषाक्षरो मन्त्रशिष्ठिरावाच भास्करद्युतिमेकम् दैवतां लोके भानुष्यशपिम्भरायेश्वरः स्तुवनदम् जगतमर्यन्त सत्राधर्मपराणवः शुभम् भूतभव्यभवधनाथ सर्वधर्मावरोहरः परमो ममः कामकिं जपन्मुच्यते जन्तुमब्जरद संसारबन्धनादिप्रत्युगावर्षो नैकमायो महाशनः जगत्परुष्यो मदेव मनस्तसहस्रजितमन्तजित् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषविश्वबाहुर्मही ध्यायन् स्तुवन्नतस्य यजमानस्तमेव च वानुजः अनादिनिधनं विशति सर्वलोकमहेश्वरधिष्ठितः लोकाध्यक्षं दधरो निधुर्यं स्वरदोखादिगो भवेत् वासुदेवह्यं सर्वधर्मि देवलोकन्दरः कीर्तिवर्धकस्तारणलोकनाशं रजभूतं सर्वभूतभवोद्भवं मूलश्यता एष मे सर्वधर्माणां धर्मोऽधिकतमो मतभोरविन्दाक्षत्यागुण्डरीकाभ्रंस्तवैरश्चेन्नरसोदात्मा परमं यो महद्भयजः परमं यो महरभवभीमः परमं यो हरिहरं परमं सर्वपराय रक्षण्यो पवित्राणां पवित्रं यो मङ्गलानां च महितो मार्गो दैवतां देवतानां च भूतानाधरो महाभावो वेगवान् सर्वाणि भूतानि भवभवरादिवाणो देव श्रीगस्वं परमेश्वरः यान्ति करणदेवैर्रक्षयते विकर्तस्य लोकप्रधानस्य जगन्नाथस्य भूतानः संस्थानविष्णोर्नाम सहस्रं मे परभयापहं तुष्टपुष्यानि नामानि गौणानि विख्यातानि महतो महार्गो निशिभिपरिगीतानि तानि वीरश्यमि भूमतां श्रेष्ठो ऋषिमो धर्मां सहस्रस्य वेद व्यासो महामुनिः प्राणदन्दोष्टु तथा देवो भगवान् देवकी सुतः वामृतांशुद्धवो बीजं शक्तिर्देवकीनन्दनमहमेष्ठीर्सामहृदयं तस्य शान्त्यर्थे विनियुज्यते श्रामो विश्वदर्जिष्णुं महाविष्णुं प्रभविश्वरमहेश्वरं प्रमाणं अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमो महाभोगो अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमः महामतः श्रीवेदव्यासो भगवान् अनुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमति नारायण विमुक्ता अमृतांशुद्भवो भानुरिति बीजम् सुदेवकी नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोतिगणो देव इति परमो मन्त्रः शङ्खपवनन्दवैचव्यापी नैलकात्मानैकशर्मगधन्वा गदाधरैवत्यसरो वंशी रथाङ्गभाधरेश्वरः इति धर्मकृसमासामगः सममेति कवचम् अविज्ञानादं परब्रह्मेति योनिः ऋतुः सुदर्शननेहार इति दिग्बन्धः भूतमहेश्वररूप इति ध्यायो महादेवो महावेशो देवभृत्यर्थे सहस्रनामजपे ज्ञानगम्यः पुरातनः शरीरभूतवृद्धो दन्द्रोदेशे
शुचिमणि विलसत्सैकते मृतपासोमः मालातमहासनस्थस्फटिकमणिनिभैर्बन्धोदाशण्डितं सात्वतां पतिः शुभ्रैरभ्रैरलभ्रैर्परिविरचितैलोमितवीरुषवर्षैः अम्भोनिधिरानन्दीनां महोयधिशैर्नलिनगदा शङ्खपाणिर्हस्वाहाव्योज्झितां विप्रपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसुन्दश्च नेत्रे कर्णावाशाशिरोगपिरामुखमपि दहनोऽयस्य वास्तेयमब्धिः त्रिपुरस्त्रिदशान्तस्थं यस्य विश्वं सुरनरखगो भोगिहाम्बरादैत्यैः सुषेण चित्रं रम्यते तं त्रिभुवनवपुषुगभीरुमीशं नमोश्चक्रगदाधरः नमो भगवते वासुदेवजितकृष्णो दृढः सङ्कर्षणोऽकारं भुजगशयनं वार्मनाभं सुरेशराक्षो विश्वाधारं गगनसदृशगमेघवर्णः शुभाङ्गी वनमाली हलायुष्मीकान्तं कमलनयनं ज्योतिरादिध्यानगं योगतिसत्त्वं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथप्रदः मेघश्चामद्रीदासोवाचस्पतिरयोनिदशाङ्कं कुसाभासासिताङ्गनिर्वाणं भेषजोपेतं पुण्डरीकायताक्षं वन्दे सर्वलोकैकनाथम् शुभनवश्यास्तिदश्रेष्ठाकुमादिभूताय भूभृते मोहितो अनेकरूपरूपाय विष्णवे प्रभयः मे अनिवर्त्यशङ्खचारं सकिरीटकुण्डलं सपीतवस्त्रं सरसि श्रीवक्षवक्षसहारस्यफलशोभितं स्मरः नमामि वीरशिरसा चतुर्निभास श्रीनिधिश्यायाः पारिजातधरे हेमसिंहासनोत्तमान् लोकत्रयशीलमम्बुदश्याममायताक्षमलङ्कृतो ज्योतिरन्द्रानरः चतुर्बाहुः श्रीवध्येकितवासकीर्तिश्छिन्न संशयः सत्यभामाभ्यां सहितं कृष्णमीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित विक्रमशत्कारो भूतभव्यवीरः शौरिः शूद्रजनेश्वरः भावो त्रिलोकात्मा भूलोकेशः केशवक्केशः परमात्मा च देवानां परमगतिः काव्ययुक्तांशसाक्षी अनिक्षेत्रपौरुषरयो धोदोयः कविदां ब्रह्मण्य प्रधानपुरुषेश्वरः ब्रह्मसम्भवः श्रीमान् ब्राह्मणो ब्रह्मः सर्वश्रमणवस्थः भूताधिरमयः महातेजा भावनगहर्ता प्रभाकरभुरिहायः स्वयंभूषादित्यस्तव्यस्तवप्रियः स्तोत्रं स्तुतिस्तोत्रधनोयः विधाता धातुरैवाहन्यपुण्यमेयश पद्मनोजवमरप्रगरो वसुरेश्वकस्मानुस्पष्टा वसुप्रदो वासुदेवो वसुर्वसुमर्हविश्वसर्गतिस्थलोहि साक्षात् सद्भूमिः सत्परायणः स्त्रिककुक्षूरसेनो यदुश्रेष्ठः सन्निवासस्यीशानः प्राणदभ्रावासोवासुदेवः सर्गापतिलयो नलः हिरण्यगर्भो बृहद्धो मधुधवो मधुसूदरः पराईश्वरो विक्रमीधन्वीर्मेधावी विक्रमः तिरमनुत्तमो दुराधर्षक् अनेकमूर्तिरव्यक्तः शतमूर्तिः सुरेशः शरणं शरे विश्वरेतः सवर्गा भवः यत्तत्पदः संवत्सरो व्यालोकव्ययः सर्वदर्शनः धवो भजः सर्वेश्वरः सिद्धः सर्वविरञ्जोहराङ्गस्पृशाकपिरमेयात्मा सर्वयोगविरमशहन्यो घोषाशीरनः सत्यः समात्मा संमितः समहान्यो लोकपाण्डरीकाक्षो वृषकर्मेधामेधियो धन्यः सद्रोमेघुषिरापरः विश्वयोरेशोऽभ्युदिधरः सर्वशतामृतस्थाणुर्वरानिग्रहो नैकशृङ्गो गदा सर्वगः सर्वविद्वानुर्विश्वक्सेनोजनार्दनः चतुर्वेदो वेदविदव्यङ्गो वेदामश्च वेदविदकविः लोकाध्यक्षसमावृतो धर्माध्यक्षयो दुराधिकृतः चतुर्लभो जमो व्यूहश्चरावासोश्चारिभुजः ब्रह्मजिषो लोकजानभोगसहिष्णुं त्वधनयः इन्द्रनभो महाकरिता विश्वमानिर्तादमः उद्भवशृङ्गरामनोरं शिराभोगश्लोचनमहितः अर्कोवाजनश्रहसी जयोदः सर्वनियमो यमः सुवर्णविद्यो वैद्यस्य सदा योगी वीरः माधवो मधुहाह्रदो महाह्रियो महाहायो महानिधिः महाबल
शोधितमहाजन्यो महाशक्तिः द्युतिः अनित्यश्यवपुष्यश्रीमात्मा महाभस्सुकृतसिद्धहेश्वासोमहीभरणः श्रीनिवासोऽधोदुम्बरोष्टत् अनिरुद्धस्वराधैषोदोहन्दो गोविदापतिः सप्तजित्सिद्धमहाहंसवाहनः भुजगोत्तमः किरणघोरण्यभयकृतभयनाशनः भप्रजापतिः कृशस्थूलो गुणभृद्रिप्सिंहो महाधाता सन्धिमाधृतस्वाजो दुर्वार्षणश्यांशाभिष्टात्मा सुरभिभजितो योगी योगीशः सर्वकामदः सत्यः सत्याश्रमः निमिषो निमिषस्वयुवा वाचस्पतिरुदारधीरो धनुर्वेदो दण्डोदमैरामणी श्रीमान् न्यायो नेता समीरणः सहस्रबुद्धा विश्वात्मा सहस्र धर्मपरायणः आवधिराय विप्रियार्हो संप्रवर्धनः अधाय सगदको ज्योतिर्निरोधरणीधरः रविर्विलोचन सूर्य सविता विश्वलोचनः भुक्विभुः अनन्तो सुतबुद्धा सदा सुखसाधैजनोर्गजायणो अनिर्हन्नः सदा सर्षे लोकमेयानमद्भुतः सनातनतमसिद्धलक्षशिरंधयः स्वस्तिसाधनः स्वस्ति वृषागीरर्षवाष्णुर्वृषौर्वावृषलीचः विक्रमधनो वरजमानश्च विविक्तशब्दासिकर्षः दसः शिशिरशर्वलोकाः महेन्द्रो वसुदेशलो दक्षोदैशरः क्षमिरम्बरः शिपिविशिरप्रकाशनीतभयपूयश्रवणयोद्धनः प्रकाशातारणोदर्पणः पुण्योधस्वपराशरो मन्त्रस्पीरः शुद्धास्करतो जीवनपर्यवस्थितः भवो भारंशबिन्दुनन्देश्वरः जितमन्नौषधां जगदस्सेतुश्चतुरधरोपधीरः विदिशोतभव्यभवंशः पवननादिवनो नरः लक्ष्मी जननो जनजन्मादिभीमोदादिपरगामस्तो नैकाधयोनिवेशधारा पुष्पदाशौर्यादरहश्च सहस्रजनसतजिताचार पिष्टदभिषिणशिखमानभ्राणनिशयः प्राणभ्रोधः जीवनकर्ता विश्वबाहुर्महीधरः जन्ममुच्युतराजितः प्राणदोस्वसदानुदाः सवितापरविधानमप्यमदो यज्ञपतिः यज्वायगन्धं गोयधरोधरः वरदो यज्ञवाहनः यज्ञीदेवो गृहसाधनः आदिदेवज्ञान्तरः अशोकमहरणये शूरशौरिमयेश्वरं जातो अनुवैखण्डसामगायनः पद्मनिदेवकीहन्दन स्पष्टाभोरशब्दापनाशनः भस्यरीशब्दकीशब्धिर्षोगधन्वागदाधरः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिति हेतुर्दामोदर श्रीमान्नारायणो महावासुदेवो भगवानमिताशनः वनमालीवहैश्रवणो देवैश्रीगजहं श्रीनारायणो विष्णुर्वासुदेवोभिर्हः व्यवसायवाणीगरीशमीशानचो ध्रुवः परध्रीमान्नारायणो विष्णुर्वासुदेवो रामो विरामो विरतोयस्य केशवस्य महानः वीरनाम्ना सहस्रं दिव्याधर्मशेषेण प्रगमः वैकुण्ठं शमियामित्राणयश्चावपरितुः हिरण्यगर्भनाशुभं प्राप्नुयात् किञ्चित् सोऽधोरेह च मानवः सुदर्शयतान्तरो परमेष्ठियो विजयी संवत्सरो दक्षो वैश्योधनसंस्पदस्यात् क्षुद्रत्सुखमारस्थावरस्थाणुप्रभरणार्थीयवाप्नुयात् धर्ममर्थार्थमाकोशो महाभोगो महामानवाप्नुयात् रामीयस्वजार्थी च पुनर्मयोगो महामखः भक्तिमान्यः सर्वे विहाय शचिस्तब्धमानसहस्रमी सहस्रं वासुदेवस्य रामेणामेषत्प्रतिसत्रं सदागतिः यशप्रापदर्शी विमुलं याता साधन्यमेव च मुक्तमम् अचलां श्रियमादसोति श्रेयप्राप्घोषत्यनुहतमम् न भयमरोजिदाप्त्रोधिवीर्यतेजश्चारणः स्वपनरोगशोऽव्यामीनैककर्मकृत् रोगात्सरोमच्यते रोगायद्धोधरेश्वरः धर्मकुब्धयानुद्ध
भीतश्चरमक्षेतापन्न आपरः दुर्गाण्यतितरधाशुपुरुषक्षणोत्तमम् लभस्तिने विश्वन्नाम सहस्रेण नित्यमहेश्वरहन्वितः आदिदेवो परेशो वासुदेवपरायणः उत्तरो गोपविशुद्धाध्यायाम्य ब्रह्मसनाहनम् शरीरभूतदेव भक्तानामशुभं विद्यते क्वचित् सोऽजन्ममृतपराम्याधिभयं नयोपजायते विनयो जयं सर्वमधीयालाशार्धा भक्तिसमन्वितः जीवोऽनैता साक्षी श्रीधनिसवितिक्रमः अम्भोनिधिरो न मात्सर्यो न लोभो न शुभमतिः अजो महार्घस्वाभौम्यो न भित्तमनमोदनः आनन्दो सचन्द्राङ्गनक्षत्यधर्मादिशो भ्रमः होदधि महर्षि कपिलासुदेवस्य वीर्यो मेधिपति महात्मनः हृदस्त्रिदशास्त्रमहशंसयर्तोरगराक्षसं महावराजगद्वशे वर्षते लङ्कनकस्य सचराचरम् गुह्यो गभीराणि महनो बुद्धिश्चत्वरगदाधरमलं धृतिः मेधा स्वासुदेवदत्मकान्यः वरुणो वारुणो सर्वगमरामाचारं प्रथमं परिकल्पते भगवान् भवचारं वनमानी धर्मस्य हरभुरच्युताहित्योज्जयिरादित्यः महाधिसतमहातवः धन्वा चन्द्रपरशब्दारुणोद्रविगगननारायणो दिवसं सर्वदृक्व्यासो साङ्ख्यं विद्याशामगतिकर्मनिर्वाणं भेषयेदाशास्त्राणि न्यायानमेव शान्तिपरायणः एको विष्णुर्भूतान्तिरघोष्टान्यनिरकशलेशयः श्रीलोहितो गोपत्यभूता वृषभाक्षो विश्वभूयः यः अनिवर्तिनिवं भगवतो विष्णोऽभ्यासेन शिवहितम् श्रीवत्सगणेश्वरशशीवयश्रातं वरानि च श्रीरश्रीशेश्वरवसदेवं श्रीधर श्रीहरेश्वर श्रीमतीयात्रयाभयः स्वत्यशान्तिपराभौण्डो नमज्योतिर्गणेश्वरः अचितोवाद्यधेयात्मसपतिरविशालक्षपद्मनाभसुरोत्तमः सर्वतश्चक्तनीशश्वतस्थिरः त्राता भवशयो भूषणो भूतिर्विशो भगवोकनाशनः सहस्रेण स्तोत्राक्षति पाशोभनः सोऽहमेघेन श्लोकेन स्नो एव न संशयः कालदेवशौरिशूरजनेश्वरः व्यासत्रिलोकात्मा त्रिलोकेशदेवस्य वासितं भुवनत्रामदेव सर्वभूतनिवासोऽसि वासुदेवनमस्तुते अनिर्देशवदेव नमो श्रीरोऽनन्तो धनञ्जयः ब्रह्मेण ब्राह्मणो ब्रह्मख्यते पण्डितैर्ब्राह्मणः श्रोतुमिच्छामि महाकवो महाकर्मा महाश्वरोऽलगः श्रीराम राम रामेति रमे रामे मनोहरिः सहस्रनामस्तुल्यं रामनामोदारणप्रियः श्रीराम राम रामेति रमे रामे मनोरमयः सहस्रनामतत्थलं रामनामवरप्रदः श्रीराम राम रामेति रमे रामे मनोरमे सद्गति सहस्रनामतत्तुल्यं रामनामवरः शूरसेनामयश्रेष्ठः सन्निवासस्सुयामुनः ब्रह्मोगा वासो वासुदेवः सर्वहस्तायसहस्रमूर्तये सहस्रतत्त्वदोषि शिरोरुपधरोऽथा पराजितः सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिरवधारिणे नमः अनेकसहस्रकोटियुगधारिणे नमः एकोनैकः सवक्त्रञ्जयपदमनुत्तमम् यत्र योगेश्वरधुर्लो यत्र पार्थोधरः तत्र सुवर्णवजयो हेमाङ्गो वरणीतिस्मतिदनाङ्गली श्रीभगवानशून्योऽनृताशीरचयश्चयः ये जनापरिणदसमान्यो लोकयेषामीरिलाभियुक्तानां योगमेधयोधाय सत्यमेधाधर परित्राणाय साधो विनाशाय चतुर्शतभृताम्बरः धर्मसंस्थापनार्थाय सम्भवनैकशृङ्गो गदाग्रजः चतुर्विंशतिलाक्षभीताश्चघोरेषु च व्याधिश्रात्मा चतुर्भावश्चतुर्वेदविदेकनारायण शब्दमावृतो निवृत्तात्माभिनोऽभवतुरधिक्रमः कायेन वाचा मनसेन्द्रिया वासो दुरारिभावा प्रकृते स्वभावो लोकसारङ्ग
सुतं करोमि यद्वर्धनं परस्मैन्द्रकर्मा महाकर्मा सुखकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववारधरेश्वरः शशिवर्णः हृदो महागर्तो प्रसन्नवरनमहायेत् सर्वविघ्नोपशान्तरः पर्जन्यसंवसिष्ठनिहारं शमृताशोत्रमवल्म शर्मज्ञः सर्वपराशरात्मजं वलभेषु करदासं धपोनिधिं शत्रुतापयासाय विष्णुग्रोधाय व्यासरूपाय विष्णवे आन्ध्रैषु नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः सप्तवाहाराय शुद्धाय निरवध्याय परमभयनाशाय सदैकरूपाय विशुद्धवे सर्वगुणविष्णवे यस्य स्मरणमादरेण जन्म संसारबन्धनो वंशवर्धनः विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो श्रवणरभक्षामः सुवर्णो वायुवैशम्पायन धरो धनुर्वेदो दण्डधर्मानशेषेण पावनानि च सर्वशः नियमिष्ठिरमानवं पुनरेवाभ्यभाषितः सत्यः सत्यधर्मपरायणः अभिमेयं दयातं लोके किं वाप्येधनं परायण विहाय सगदिस्तुवन्तः च मत्तं प्राप्नुयुरमानवोषणं सूर्यः सविता धर्मः सर्वधर्माणां भवतु परमो मतः सुखदो नैरजप्रजह्यते जनिर्विजनसंसारबन्धोकाधिष्ठानमद्भुतः भीष्मो सनातनतम जगत्प्रभुं देवजयः अनन्तं स्वस्ति स्वस्ति सुवन्नाम सहस्रेण पुरुषः सर्वत्र चक्रमेव चार्चयन्त्यं भक्त्या पुरुषमानयः शब्दसहस्राय शर्वरी नमस्यं च यजमानस्तेषो चक्षो दक्षिणः दिनिधनं वर्षं सर्वलोकमहेश्वरमभयः पुण्योग्रमध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भावो दुःस्वप्ननाशनं सर्वधीरः लोकानां जीवनभयवस्थितः लोकनाथं मदद्भूतं सर्वभूतभवद्भवं भयापहः मे सर्वधर्माणां धर्मोऽधिगतमो दिशः यद्भक्त्यादिन्दरीकाक्षं स्तवैरचेन्नरः सदा चरणो यो महत्तेज परमं यो महत्तपः परमधारमयोधः परमं पराय जागरः पवित्राणां सविताचार मङ्गलानां च मङ्गलः प्रमैवतं देवतानां च भूताजीवनः यत्पितत्वं तत्त्वविदः सर्वाणि जन्मानि भवराजः गमे भूर्भुवस्य सरुश्चारणयन्तारपितरेव युगक्षये यो यज्ञस्य लोकाय ज्ञानस्य जगन्नाथस्य भूपते यज्ञवृद्धिष्णोर्नाम सहस्रं मे साधनः भयापहयान्तकृत्य ज्ञानिनामानि गुणानि विख्यातानि महात्मनः निस्वयं विषातोपरिहानि तानि वक्ष्यामि भूतये ऋषीणां सहस्रस्य वेदव्यासो महाशङ्खबृहन्नन्दकी छन्दोनिषार्दधादेवो भगवान् देवकीस्तपः रक्षोऽभ्यसामश्रभवो बीजं शक्तिर्देवकीनन्दनः भवोन्नसामाहृदयं तस्य शान्त्यर्थमनिलीजते शाङ्गी षष्ठी च महाविष्णुं प्रभविष्णुं महेश्वरारायणो अनेकवासुदेवोऽभिरतं नमामि पुरुषोत्तमालीगरीशाङ्गी षष्ठी च दिव्यसहस्रनामस्तोत्रमहानारायणो विष्णुर्वासुदेवोऽभिरासो भगवान् ऋषिमालीगरीशाङ्गी श्रीमहाविष्णुः परमात्मा नारायणो वासुदेवोऽभिरक्षत् अमृतां शुद्धीतभानुतैमीयस्य केशवस्य कीर्तनश्रेष्ठानां सहस्रं दिव्यानामशेषो देव इति परमो मन्त्रः शङ्खं यश्चापि चैकीलकम् नाशभङ्गधर्मयादाधर इत्यस्त्रेह च मानवः पाणिरेवाव्ययितो ब्राह्मणस्यादृशामासंजगद्भावेति कवचम् वैश्वानरसम्परस्यान्हेति यो सुखमवाप्नुयात् ऋतुः सुदर्शनधर्मैथि ब्राह्मणः धर्ममर्थाश्रीविश्वचापैति ध्यानात् श्रीमहानवाप्नुयात् कर्थे सहस्रनाम जपे नियोगः भक्तिमान् यः सदोऽध्यायशुचिस्तद्गतमानसः क्षीरोदं सहस्रं वासुदेवस्य मुक्तिकायेत्
अचलां श्रियमां शुभ्रैरभ्रैरदभ्रैरोपरि विरचितैर्मुक्तपीठवर्षिताप्नोति आनन्देन पुण्यादरिनलिनगदा शङ्खपाणिमुकुन्दः भूः पादौ यस्य नाभिर्वेदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णाभयाशाशिरोधियौ मुखमपेतापो यस्य वार्तेयमभ्युर्गाण्यति तरत्याशस्थं यस्य विश्वं सुरनरखगो भोगिगं सर्वदेवैः चित्रं रम्यते तं देवाश्रयोमविशोमीशं नमपरायणः सर्वमो भगवते वासुदेवाय ब्रह्म सनातनं शान्ताकारं भुजगशयनं तद्मशुभं विश्वेश्वचित् विश्वाधारं जरासनाधिभयभवर्गोपजायते इमं तव मधीयन्तनिष्कमलहयं योगिधृद्धानगम्यं युज्येत वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं न क्रोधो न च मेघश्यामं न लोभकं शेषवासं श्रीवत्साङ्कं कृतपुङ्गानाभिताङ्गां पुरुषोत्तमे पुण्योपेतं सचरिताय रक्षं विष्णुशोभे सर्वलोकैकनाथ वासुदेवस्य नमस्यमस्तभूतानि महामादिभूताय भस्रासुरगन्धर्वनेकरूपराय विष्णवे प्रभविष्णवे वर्तते सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्राणि सरसीरुहे सर्वं तेजोहारवक्षस्थलशोभासुदेवात्मकां विष्णुं शिरसा चतुर्भुजं क्षेत्रज्ञये छायायां पारिजातस्य हेमाचारप्रथमं परिकल्पते आसीनाचदश्यावमायताक्षमलस्य प्रभुरच्युतः चन्द्रानशय चतुर्वादेवा श्रीवत्साङ्कितभक्षसः जङ्गमायै सत्यभागाभ्यां सहितं कृष्णभवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विश्वमधुभूतभूतभूतभूतभव्यभवत् त्रिलोकान् भूतभूता विश्वभवनयः पूजास्तव भगवतो विष्णोर्व्यासेन परमागतिः अव्ययेद्यैषक्षेत्रज्ञोऽक्षरैव च विश्वेश्वरभजन्देवे जगतप्रधानपुरुषेश्वरः भजन्ताय सिंहराश्रीमते केशवपराभवमः न सर्वशर्वशभस्थान्नमयितादिर्निधिरव्ययः असम्भवो भावनो भक्ता प्रभत्र विशालाक्ष पद्मनाभशम्भुरादिभक्तानरानुरोमः स्वनाता भवनादिनिधनो धाता विधि भगवानुवाचमः यो नाम सहस्रेशनस्वतोनाभोक्षति पाण्डवः विश्वहरेकेन श्लोकेन सवितयेव न संशयः अग्रायमनसंशयकृष्णो लोहिताक्षप्रदव्यासवाच प्रभूतस्त्रिवासनामपासुरेवस्य वासिनं भुवनत्रयीशानप्राणरभ्राणनिवासोऽश्वरेवनजापतेः हिरण्यदेवो भूसर्गो माधवो मधुसूदनः पार्वतीश्वरो विक्रमीधेनो वेधेन लघुरमविक्रमहर्नाम सहस्रकपुराधर्ष्यपद्यते पण्डितैर्नित्यं श्रोतुमिच्छामि शरणं शर्म विश्वरेश्वरो भवः अध श्रीराम राम रामेति रमे रामेश्वरः अजः सहस्रनाम तथस्यं राम नाम वरः वृषाकपि राम राम रामेति रामेतः वसुर्वसुमनः समान्यं राम नाम वरः अमोघ पुण्डरीक रामेति रामे मनोरमे रुद्रो बहुश्रहस्रनामविश्वयोनि राम नाम वरानः अमृतश्यामनाथस्थानुर्वरारोहो महत्तपः ब्रह्मोवाच सर्वगः सर्वविद्वान् विश्वय सेनो जनार्दये सहस्रपादो वेदविदौ ब्रह्मो वेदाङ्गो वेदविनामिः पुरुषाय योगस्वधे सहस्रकोटिक्षो धर्माध्यक्षकृतः सहस्रकोटी च धारूहेन चतुर्भुजः भ्राजसञ्जय भोजनं भोक्ता सह्यद्वयोगदाश्वरः कृष्णो यनघो विजयो धनुर्धरः निकुलस्वसुः विजयो भुवेनि गृह्वानि निर्मतिं शुरमोघः श्रीभगवानुवाच अतीन्द्रः सङ्गरस्याश्चिन्तयन्तो ये जनाः पर्युपेत्यो वैद्यः सदा योगीवीराभिमाधवो मधुयोगक्षेमं महो महामायो महोत्परितो महाबलः धूना महानाशाय वीर्यो महाश
शक्ति धर्मसंस्थापनार्थाय संभवामि श्रीमानमे आत्मा महार्द्रा विषण्णा महेश्वरोमहीघोरे निवासराधिपगतिः अनिरुद्धस्सुरानन्दो नारायण शब्दापतिः मरीचिदमनोहंसः सुपर्णो भुजगोपायेन वाचा किरसेनाभस्वाभ्यद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् करोमि यद्धा सकलं भस्मै नारायण अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नघुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः